अधो निश्चामिदस्यान्तेनाभ्यामुपरितिष्ठति ज्ञानमालाकुलं भाति विश्वस्यायतनं मातु संततगुं शिराभिस्तुलं भस्याकुलसन्निभं तस्यां ते सुषुलं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर् विश्वार्चर विश्वतोमुखः समग्रभुग्विभजन् तिष्ठन्नाहारमजनक्रिमिः प्रियमूर्ध्वमधस्यायेनस्मयस्तस्य सन्ततः संतापयति सुन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणियो ऊर्ध्वविमस्ततः नीलसो यथमध्यस्थाद्युल्लेखेमभास्करः नीवारसोगवर्तन्वे वेदाभाः स्वस्तिनुपुमा तस्यास्य गाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्मतितस्सहरिसेन्द्रस्वक्षरः परमस्वराट् राजाधिराजाय प्रदयदायिने नमो वयं वै श्रवणाय गुरुमहे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो